अथ पञ्चविंशः सर्गः। सा विनीयतमायासमुपस्पृश्य जलम् शुचि चकार माता रामस्य मङ्गलानि मनस्विनी। न शक्यसे वारयितुम् गच्छेदानीम् रघूत्तमा। शीघ्रम् च विनिवर्तस्व वर्तस्व च सताम् क्रमे। यम् पालयसि धर्मम् त्वम् धृत्या च नियमेन च स वै राघवशार्दूलधर्मस्त्वामभिरक्षतु। येभ्यः प्रणमसे पुत्रदेवेष्वायतनेषु च ते च त्वामभिरक्षन्तु वने सह महर्षिभिः। यानि दत्तानि तेऽस्त्राणि विश्वामित्रेण धीमता तानि त्वामभिरक्षन्तु गुणैः समुदितम् सदा। पितृशुश्रूषया पुत्रमातृशुश्रूषया तथा सत्येन च महाबाहो चिरम् जीवाभिरक्षितः। समित्कुशपवित्राणि वेद्यश्चायतनानि च स्थण्डिलानि च विप्राणाम् शैलावृक्षाः क्षुपाः ह्रदाः पतङ्गाः पन्नगाः सिंहास्त्वाम् रक्षन्तु नरोत्तमा। स्वस्ति साध्याश्च विश्वे च मरुतश्च महर्षिभिः। स्वस्ति धाता विधाता च स्वस्ति पूषा भगोर्यमा। लोकपालाश्च ते सर्वे वासवप्रमुखास्तथा ऋतवः षट् ते सर्वे मासाः संवत्सराः क्षपाः। दिनानि च मुहूर्ताश्च स्वस्ति कुर्वन्तु ते सदा। श्रुतिस्मृतिश्च धर्मश्च पातु त्वाम् पुत्र सर्वतः। स्कन्दश्च भगवान् देवः सोमश्च स बृहस्पतिः। सप्तर्षयो नारदश्च ते त्वाम् रक्षन्तु सर्वतः। ते चापि सर्वतः सिद्धा दिशश्च सदिगीश्वराः। स्तुता मया वने तस्मिन् पान्तु त्वाम् पुत्र नित्यशः। शैलाः सर्वे समुद्राश्च राजा वरुण एव च। द्यौरन्तरिक्षम् पृथिवी वायुश्च सचराचरः। नक्षत्राणि च सर्वाणि ग्रहाश्च सह दैवतैः। अहोरात्रे तथा सन्ध्ये पान्तु त्वाम् वनमाश्रितम्। ऋतवश्चापि षट्चान्ये मासाः संवत्सरास्तथा कलाश्च काष्ठाश्च तथा तव शर्म दिशन्तु ते। महावनेऽपि चरतो मुनिवेशस्य धीमतः तथा देवाश्च दैत्याश्च भवन्तु सुखदाः सदा। राक्षसानाम् पिशाचानाम् रौद्राणाम् क्रूरकर्मणाम् क्रव्यादानाम् च सर्वेषाम् मा भूत्पुत्रकते भयम्। प्लवगा वृश्चिकादंशा मशकाश्चैव कानने सरीसृपाश्च कीटाश्च मा भूवन् गहने तव। महाद्वीपाश्च सिंहाश्च व्याघ्रा वृक्षाश्च दंष्ट्रिणः महिषाः शृङ्गिणो रौद्रा न ते द्रुह्यन्तु पुत्रक। नृमांसभोजना रौद्रा ये चान्ये सर्वजातयः। मा च त्वाम् हिंसिषुः पुत्र मया सम्पूजितास्त्विह। आगमास्ते शिवाः सन्तु सिद्ध्यन्तु च पराक्रमाः। सर्वसम्पत्तयो रामः स्वस्ति माम् गच्छ पुत्रक। स्वस्ति ते स्त्वान्तरिक्षेभ्यः पार्थिवेभ्यः पुनः पुनः। सर्वेभ्यश्चैव देवेभ्यो ये च ते परिपन्थिनः। शुक्रः सोमश्च सूर्यश्च धनदोऽथयमस्तथा पान्तु त्वामर्चिता रामदण्डकारण्यवासिनम्। अग्निर्वायुस्तथा धूमो मन्त्राश्च ऋषिमुखच्युताः। उपस्पर्शनकाले तु पान्तु त्वाम् रघुनन्दना। सर्वलोकप्रभुर्ब्रह्मा भूतकर्तृ तथर्षयः। ये च शेषाः सुरास्ते तु रक्षन्तु वनवासिनम्। इति माल्यैः सुरगणान् गन्धैश्चापि यशस्विनी स्तुतिभिश्चानुरूपाभिरानर्चायतलोचना। ज्वलनम् समुपादाय ब्राह्मणेन महात्मना हावयामास विधिना राममङ्गलकारणात्। घृतम् श्वेतानि माल्यानि समिधश्चैव सर्षपान् उपसम्पादयामास कौसल्या परमाङ्गना। उपाध्यायः स विधिना हुत्वा शान्तिमनामयम् हुतहव्यावशेषेण बाह्यम् बलिमकल्पयत्। मधुदध्यक्षतघृतैः स्वस्ति वाच्यम् द्विजांस्ततः वाचयामास रामस्य वने स्वस्त्ययनक्रिया। ततस्तस्मै द्विजेन्द्राय राममाता यशस्विनी दक्षिणाम् प्रददौ काम्याम् राघवम् चेदमब्रवीत्। यन्मङ्गलम् सहस्राक्षे सर्वदेव नमस्कृते। वृत्रनाशे समभवत्तत्ते भवतु मङ्गलम्। यन्मङ्गलम् सुपर्णस्य विनता कल्पयत्पुरा। अमृतम् प्रार्थयानस्य तत्ते भवतु मङ्गलम्। अमृतोत्पादने दैत्यान् घ्नतो वज्रधरस्य यत्। अदितिर्मङ्गलम् प्रादात् तत्ते भवतु मङ्गलम्। त्रीन् विक्रमान् प्रक्रमतो विष्णोरमित तेजसः। यदासीन्मङ्गलम् राम तत्ते भवतु मङ्गलम्। ऋषयः सागराद्वीपा वेदा लोकादिशश्च ते। मङ्गलानि महाबाहो दिशन्तु तव सर्वदा। इति पुत्रस्य शेषाश्च कृत्वा शिरसि भामिनी। गन्धैश्चापि समालभ्य राममायतलोचना। औषधीम् च सुसिद्धार्थाम् विशल्यकरणीम् शुभाम्। चकार रक्षाम् कौसल्या मन्त्रैरभिजजाप च। उवाचापि प्रहृष्टेव सा दुःखवशवर्तिनी। वाङ्मात्रेण न भावेन वाचा संसज्जमानया। आनम्य मूर्ध्नि चाघ्राय परिष्वज्य यशस्विनी। अवदत्पुत्रमिष्टार्थो गच्छ राम यथा सुखम्। अरोगम् सर्वसिद्धार्थमयोध्याम् पुनरागतम्। पश्यामि त्वाम् सुखम् वत्स सन्धितम् राजवर्त्मसु। प्रणष्टदुःखसङ्कल्पा हर्षविद्योतितानना। द्रक्ष्यामि त्वाम् वनात् प्राप्तम् पूर्णचन्द्रमिवोदितम्। भद्रासनगतम् राम वनवासादिहागतम्। द्रक्ष्यामि च पुनस्त्वाम् तु तीर्णवन्तम् पितुर्वचः। मङ्गलैरुपसम्पन्नो वनवासादिहागतः। बद्ध्वाश्च मम नित्यम् त्वम् कामान् संवर्धया हि भोः। मयार्चिता देवगणाः शिवादयो महर्षयो भूतगणाः सुरोरगाः। अभिप्रयातस्य वनम् चिरायते हितानि काङ्क्षन्तु दिशश्च राघव। अतीव चाश्रुप्रतिपूर्णलोचना समाप्य च स्वस्त्ययनम् यथाविधि। प्रदक्षिणम् चापि चकार राघवम् पुनः पुनश्चापि निरीक्ष्य सस्वजे। तया हि देव्या च कृतप्रदक्षिणो निपीड्य मातुश्चरणौ पुनः पुनः। जगाम सीता निलयम् महायशाः स राघवः प्रज्वलितस्तया श्रिया। इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये अयोध्याकाण्डे 25 सर्गः।